अर्थतंत्रोक्तम देवी सूक्तम नमो देव्यै महादेव्यै शिवाय सत्तम नमः नमः प्रकृत्यै भद्राय नियतां प्रणतां समतां रौद्राय नमो नित्याय गौराय धत्राय नमो नमः ज्योत्स्नाय चेन्दुरूपिण्यै सुखाय सत्तम नमः कल्याणय प्रांता वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्म्यै सवर्णे ते नमो नमः दुर्गाय दुर्गपराय सराय सर्वकारणे ख्यात्याय तथैव कृष्णाय धूम्राय सत्यम नमः अतिसौम्यति रौद्राय नतास्तये नमो नमः नमो जगत प्रतिष्ठाय देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणां धिष्ठात्री भूतानां चाखिलेषु या भूतेषु सत्तम तस्यै व्याप्तिदेव्यै नमो नमः चित्तरूपेण या कृतमेतद्व्याप्य स्थिता जगतं नमस्तस्यै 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 नमो नमः स्थिता सुरः पूर्वं भीष्टं संश्रया तथा सुरेन्द्रेण दुनेषु सेविता करोतु सा न शुभहितेश्वरीं शुभानि भद्रायन् भिहन्तु चापदा या साम्प्रतं चौद्यते दैत्यापिति रश्माभिरिषा सुरैर्नमस्यते या च स्मृता तक्ष्णमेव हन्ति न सर्वपदो भक्ति विनर्मे मूर्तिर्भिः